यो दुष्यतपद आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपद आयतनवान् भवति एवं वेद यो पामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनं आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनवान् भवति एवं वेद यो पामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनं आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनं आयतनवान् भवति एवं वेद यो पामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनं आयतनवान् भवति यः पर्जन्यश्चायतनं वेद आयतनवान् भवति आपो वै पर्जन्यश्चायतनं आयतनवान् भवति एवं वेद यो पामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनं आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनं भवति एवं वेद योत्सरां प्रतिष्ठतां वेद तत्येव तिष्ठति किञ्चित् विष्णोर्बलबाहुः प्रातिष्ठिक्यम्बरायणो एको यद्धारयन् देवः रेजसि रोदसि उभे वाताद्विष्णोर्बलबाहुः अक्षरादीप्तिरुच्यते त्रिपदाब्धारयन् देवः यद्विष्णोरेकमुत्तमम् आदुगन्धप्रदर्श्व बुद्धमादवसन्दम आदित्ये चन्द्रवन्दान गर्भमादिः पुमानो इति सिक्तगो सूर्यगतो चन्द्रमसेन संकृते वारागुञ्जनया क्लेशं विहेको तत्रहुञ्जने पुरुषत्वविद्मसाक्षस्य महादेवस्य धीमहि तन्नो प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो प्रचोदयात्